ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थं पठन्तः स्मः। अत्र धातुस्वरप्रकरणम् अस्माभिः अस्य ग्रन्थस्य पठ्यमानं वर्तते। अस्य धातुस्वरप्रकरणस्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः सूत्रं पठितं धातोः इति। धातोः अस्य अर्थः दृष्टः। धातोः अन्तः उदात्तः स्यात्। गोपायतन्नः इति असि सत्यः इति वाक्यद्वये गोपायतम् असि इति एतद् उदाहरणद्वयम् अस्माभिः अत्र पठितम्। ततः स्वपादिहिंसामच्चनिटि इति अग्रिमं सूत्रं वयं पठितवन्तः। स्वपादीनां हिंसेश्च अनित्यजादौ लसार्वधातुके परे आदिः उदात्तः वा स्यात् इति सूत्रस्य अर्थः दृष्टः। स्वपादिरदाद्यन्तरगणः भवति इति तत्र सूचना कृता ग्रन्थकारेण। स्वपन्ति, श्वसन्ति, हिसन्ति इत्यादीनि उदाहरणानि साधितानि। विकल्पेन अयमादिरुदात्तः भवति इति कृत्वा तत्र उक्तं पक्षे प्रत्ययस्वरेण मध्योदात्तता। स्वपन्ति, श्वसन्ति, हिंसन्ति इमानि उदाहरणानि तत्र दृष्टानि। किञ्च वृत्त्यनुरोधेन नाम काशिकाग्रन्थानुरोधेन ङिति एव इष्यते इति तत्रत्यं वचनमपि अत्र आनीय प्रदत्तवान् ग्रन्थकारः। तत्र तेन नेह स्वपनानि हिनसानि अत्र ङित्परकत्वं न भवति इति कृत्वा अयम् उक्तः आदिरुदात्तः नात्र भवति। ततः अग्रिमं सूत्रम् अस्माभिः पठितम् अभ्यस्तानामादिः इति। अनित्यजादौ लसार्वधातुके परे अभ्यस्तानामादिरुदात्तः स्यात् इति अर्थः दृष्टः। ये ददति प्रिया वसु इति उदाहरणं पठितं। परत्वाच्चित्स्वरमयं बाधते दधाना इन्द्रे इति च उदाहरणं तत्र दृष्टम्। सम्यक्। ततः अग्रे सूत्रं पठितम् अनुदात्ते च इति। अविद्यमानोदात्ते लसार्वधातुके परे अभ्यस्तानामादिरुदात्तः इति सूत्रस्य अर्थः पठितः। दधासि रत्नं द्रविणं च दाशुषे। दधासि इत्यत्र एषा आदिरुदात्तस्वरव्यवस्था दृष्टा। अविद्यमानेति किं दधात्यत्र प्रकृते तु नाम अविद्यमानोदात्तपरकत्वम् अविद्यमानोदात्तलसार्वधातुकपरकत्वं न भवति इति कृत्वा अयमुक्तः आदिरुदात्तः प्रकृते न भवति इति। ततः भीहृभ्रूः मदजनधनदरिद्राजागरां प्रत्ययात् पूर्वं पीति इति अग्रिमं सूत्रम् अस्माभिः पठितम्। अस्य अर्थः दृष्टः। भीप्रभृतीनाम् अभ्यस्तानां पीति लसार्वधातुके परे प्रत्ययात् पूर्वम् उदात्तं स्यात्। योगनिहोत्रं जुहोति ममत्तु नः परिज्म जजनत् माता यद्वीरं दधनत्
जागर्षित्वम् इति इमानि उदाहरणानि क्रमशः अत्र दृष्टानि। तत्र सूत्रे यानि न दत्तानि उदाहरणानि तानि अपि अत्र व्याख्यायाम् अस्माभिः दृष्टानि। बिभेति, जिह्रेति, बिभर्ति इत्यादीनि, दरिद्राति इति चापि दृष्टं। समीचीनम् इति एतावन्ति सूत्राणि अस्माभिः गते पाठे पठितानि। किञ्च प्रकृतसूत्रे नाम भीह्रि भ्रूः मदजन इत्यादि सूत्रे पूर्वग्रहणात् सौवर्यः सप्तम्यः नाम स्वरसम्बद्धाः सप्तम्यः अथवा स्वरप्रकरणे याः सप्तम्यः सन्ति तदन्तसप्तम्यः भवन्ति इति तत्र सिद्धान्तः उक्तः। तेन तत्र विशिष्टं प्रयोजनं व्याख्यायाम् अस्माभिः पठितम् इति। अयमेतावान् विषयः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। चङ्न्यतरस्यां चङन्तस्येत्यर्थो न तु रिति परतश्चङि परत इति नन्वेवं चतुर्षसि इत्यत्रापि शसन्तस्य प्राप्नोति शसग्रहणसामर्थ्यान् न भविष्यति। यदि हि चतुरश्शसि इत्यनेन शसः उदात्तत्वम् इष्टं स्यात् ततः ऊडिदं पदात् इत्यस्यानन्तरं चतुरश्च इत्येव ब्रूयात्। तत्रा सर्वनामस्थानग्रहणानुवृत्त्या षट् त्रिचतुर्भ्यो हलादिः इति हलादेः उदात्तविधानाच्च शस एव भविष्यति इति। एतावत्पर्यन्तं व्याख्याभागञ्च वयं गते पाठे पठितवन्तः। अयं प्रथमः पाठः धातुस्वरप्रकरणस्य अस्मत्क्रमे प्रवृत्तः अभूत्। अधुना तत्र अग्रिमं सूत्रं पठनीयम् अस्ति। अग्रिमस्य च द्वितीयस्य पाठस्य आरम्भः धातुस्वरप्रकरणस्य अस्माकं क्रमे भवति। तत्र मूले व्याख्यायाञ्च सूत्रारम्भः दृश्यते लिति। लिति इति नाम अत्र सूत्रे एकमेव पदं भवति। सप्तमी विभक्तेः एकवचनान्तम् इदं लिति इति पदं भवति। एवं किल? आम्, प्रकृते तत्र भीह्री हुमदजनधन दरिद्रा जागरां प्रत्ययात् पूर्वम् इति अस्मात् सूत्रात् प्रत्ययात् पूर्वम् इति अनुवर्तते। किञ्च उदात्तः इत्येतस्य अनुवर्तनञ्च अस्ति एव। कर्षात् पदो घञोन्त उदात्तः सम्यक् इत्यस्ति। आम्, तर्हि कः सूत्रार्थः भवति? व्याख्याता कथयति पूर्वसूत्रात् प्रत्ययात् पूर्वमिति वर्तते। तदाह प्रत्ययात् पूर्वमिति मूले द्रष्टव्यं, सूत्रार्थः द्रष्टव्यः। प्रत्ययात् पूर्वम् उदात्तम् इति प्रत्ययः यः कोऽपि प्रत्ययः तस्मात् यः पूर्वः भवति तस्य उदात्तत्वम् अथवा उदात्तः स्वरः भवति इति भावः। पूर्वम् उदात्तमिति सामान्य नपुंसकत्वं प्रयुक्तं वर्तते। सामान्यत्वात् नपुंसकलिङ्गप्रयोगः अत्र कृतः इति द्रष्टव्यम्। एवं खलु? चिकीर्षकः इत्यस्ति। अत्र व्याख्याता किमपि कथयति अस्तु। ततः पूर्वं व्याख्याता किं कथयति? तेन स्वरविधौ सप्तम्याः तदन्तत्वज्ञापनात् लिदन्तस्य स्वरो न शङ्कनीयः इत्यस्ति। लिदन्तस्य स्वरः न भवति, एवं खलु? परन्तु लिति प्रत्यये परतः पूर्वं विद्यमानः यः भवति तस्य उदात्तविधानं भवति। प्रत्ययात् पूर्वं नाम अत्र प्रत्ययात् पूर्वम् इति अत्र अनुवर्तते इति भावः।
नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति एव अत्र प्रवर्तते, न तु सप्तम्याः तदन्तत्वज्ञापनात्, नाम प्रकृते सप्तम्यन्तस्य अयं स्वरः भवति इति न व्याख्येयं, परन्तु लिति परतः पूर्वं विद्यमानस्य प्रकृते उदात्तस्वरविधानं भवति इति भावः। एवं खलु। चिकीर्षक इति इत्यस्ति, व्याख्याता कथयति चिकीर्षक इति चिकीर्षेति, वारद्वयं किमर्थं लिखितवान्, आम् एकं व्यर्थं, चिकीर्षेति लिखति, एवं खलु, परन्तु मूले तु चिकीर्षकः इत्येव खलु, अतः चिकीर्षेति इति यद् लिखति तस्य अपसारणं शक्यं कर्तुं, यदि भवतां पुस्तके अपि एवं द्विरुक्तिः जाता अस्ति। अस्तु, कथयति सन्नन्तात् णुल् चिकीर्ष इति सन्नन्तः धातुः भवति, कथं भवति सर्वापि प्रक्रिया पूर्वम् अस्माभिः सुपठितैव। सन्नन्तात् णुल्, तस्य अकादेशः केन, णुल् केन, णुल् त्रिचौ इत्यनेन, अकादेशः केन, युवोरनाकौ इत्यनेन। सम्यक्। सनोतो लोपः, नाम सनः यः अकारः तस्य अतो लोपः इत्यनेन लोपः भवति। चिकीर्ष अक, चिकीर्षक, ककारे अकारः उदात्तः, एवं खलु। तत्र किमुक्तं, प्रत्ययात् पूर्वम् उदात्तं। वस्तुतः ककारे अकारः उदात्तः इति कथम्? अत्र तु लित् परकत्वे लिति प्रत्यये परतः ततः पूर्वं विद्यमानस्य खलु उदात्तविधानं भवति। अतः व्याख्यात्रा यदुक्तं तत्र सङ्गतिः द्रष्टव्या, परन्तु प्रकृते चिकीर्ष णुल्, णुल् लित् अस्ति, एवं खलु, तस्य उ अवशिष्य तस्य अक इति क्रियते। अकः अक इत्येतस्य आदेशस्यापि लित्वम् अस्ति एव। अतः प्रकृते चिकीर्ष अक, अतो लोपः इत्यनेन चिकीर्ष इत्यत्र अकारस्य तु लोपः भवति खलु, अतः चिकीर्ष, नाम की इत्यत्र यः ईकारः वर्तते तस्य प्रकृतसूत्रेण लिति इत्यनेन उदात्तत्वं भवति। अनुदात्तं पदमेकवर्जम् इत्यनेन अन्येषाम् अनुदात्तत्वं भवति। अनुदात्तर्ष, ष इत्यत्र यः अकारः वर्तते ततः तस्य यः अकारः वर्तते तस्य उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितत्वं भवति। ततः परतः क इत्यस्य यः अकारः वर्तते तस्य स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः भवति इत्यपि द्रष्टव्यम्। अथ ककारे अकारः उदात्तः इति यत् व्याख्याता कथयति तद् युज्यते वा द्रष्टव्यं। शेखरकारः किं कथयति, अत्राभ्यस्तानाम् इति न सम्बध्यते ष्ठलो लित्करणात्, अस्तु चिकीर्षक इति, अत्र परत्वादल्लोपः, अस्तु, न च स्वरो नित्यः शब्दान्तरस्य प्राप्त्या तस्य अनित्यत्वात् लोपोऽप्यनित्यः, स्वरभिन्नस्य प्राप्तेः स्वरदीर्घयरोपेषु लोपाजादेशस्य स्थानिवत्वात् निषेधादि ईकारः उदात्तः। पश्यन्तु, ईकारः उदात्तः इति कथयति। अतः ककारे अकारः उदात्तः इति यत् कथयन् अस्ति तद् द्रष्टव्यं, नाम कथं समन्वयनं तत्र कृतम्, अथवा नाम आद्युदात्तश्च, प्रत्ययस्य आदिः उदात्तः भवति, तया दृष्ट्या इदमुच्यमानमस्ति वा इत्यपि चिन्तनीयं। परन्तु प्रकृतसूत्रेण तु लितिपरतः चिकीर्ष इत्यस्य ई इत्येतस्य की इत्यत्र विद्यमानस्य अचः तत्र उदात्तत्वम् अवगन्तव्यम्। अस्तु, अग्रे प्रकृते किं कथयति व्याख्याता इति द्रष्टव्यं। न च अल्लोपस्य स्थानिवत्वम्, एवं खलु, अतो लोपः इत्यनेन अल्लोपः कृतः खलु, तस्य स्थानिवत्वं स्यात्, स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ। कुतः? स्वरविधौ तन्निषेधात्, तन्नाम नपदान्तद्विर्वचनवरेयलोपस्वर, एवं खलु। क्वचित् पुस्तके भौरिकिविधम् इति उदाहरणं दृश्यते इति प्रायः वक्तुः अभिप्रायः। भौरिकिविधम् ऐषुकारिभक्तम् इति दृश्यते। भौरिकिविधम् ऐषुकारिभक्तम् इत्यपि उदाहरणद्वयं दृश्यते। तत्र भौरिक्याद्येषु कार्यादिभ्यो विधल्भक्तलौ इति
विषयोदेशे इत्यस्मिन् अर्थे यथाक्रमं भौरिकीशब्दात् ऐषुकारिशब्दाच्च विधल्भक्तलौ ज्ञेयौ कौ प्रत्ययौ इति भावः। तर्हि तत्र तदेव प्रत्ययात् पूर्वम् उदात्तविधानं तत्रापि यथा यथम् अवगन्तव्यमेव भवति। समीचीनम् इति अत्र अस्ति कश्चन विशेषः। एतावान् विशेषः। अधुना अष्टाध्याय्याम् अव्यवहितम् एव अग्रिमं सूत्रं 94 अधुना वयं पठामः। तत्र व्याख्याता इङ्गितं करोति मूलसूत्रं प्रति आदिर्णमुलि इत्युक्त्वा। मूलं पश्यामश्चेत् सूत्रम् अस्ति आदिर्णमूल्यन्यतरस्याम् इति। तत्र आदिः इति प्रथमाविभक्तेः एकवचनान्तं भवति। णमुलि इति सप्तमीविभक्तेः एकवचनान्तं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति। प्रकृते तत्र अभ्यस्तानामादिः इति सूत्रात् इति समग्रं नैव अभ्यस्तानाम् इति अनुवर्तते एवम्। आदिः तु अत्र अस्ति एव। कर्षात् ततो घञोन्त उदात्तः इत्यस्मात् उदात्तः इति च लभ्यते। समीचीनं। सूत्रार्थः द्रष्टव्यः। व्याख्याता इङ्गितं करोति अभ्यस्तानामिति। तत्र सूत्रार्थः मूले द्रष्टव्यः। अभ्यस्तानाम् आदिः उदात्तः वा णमुलि परे णमुलि परतः। अपि च सर्वत्र भवन्तः इदम् अवधानं कुर्वन्तः सन्ति खलु। सर्वत्र वयं धातुस्वरविधानमेव कुर्वन्तः स्मः इत्यपि चिन्तनीयम्। यः आदिः अभ्यस्तानाम् अस्ति सः णमुलि परतः उदात्तः भवति इति। किमुदाहरणम् इति चेत् णमुलि परे इति तत्र व्याख्याता इतोपि किमपि कथयन् अस्ति। ततः पूर्वं वयं पश्यामः व्याख्याता किं कथयन् अस्ति नाम उदाहरणे प्रवेशात् पूर्वं पश्यामः। तत्र यद्यपि लोलूयमिति प्रतीकम् उपादाय एकाक्षु धातुषु एकः अच् येषां धातूनाम् एकाचः धातवः एकाक्षु धातुषु लित् स्वरस्य अस्य च विशेषाभावात् अनेकाजुदाहृत इति हरदत्तग्रन्थात् अभ्यस्तेति निवृत्तम् इति प्रतीयते। तथापि आर्थिकार्थकथनपरतया नेयम्। अस्तु, अयं भिन्नः विषयः। एकवारं रूपसिद्धिं कृत्वा आगच्छामः। णमुलि पर इति इत्यत्रापि किमपि कथयति। किं कथयति एतदपि पठामः एकवारं। णमुलि परे इति यद्यपि सौवर्यः नाम स्वरसम्बद्धाः सप्तम्यः याः वर्तन्ते सौवर्यः सप्तम्यः तदन्तसप्तम्यः इति भीह्रीति सूत्रे व्यवस्थापितत्वात् णमुलन्तस्य आदिरुदात्तः भवति एवं खलु। णमुलन्तस्य आदिरुदात्तः भवति इति सूत्रार्थेन भाव्यं। तथापि फले विशेषाभावात् एवमुक्तिरिति प्रतिभाति इति कथयति। णमुलन्तस्य वा अथवा तद्भिन्नस्य वा इति तत्र विशेषः नास्ति इति कृत्वा णमुलि परे इति उक्तिः कृता मूले इति कथयति अयं जनः। सम्यक्। इतः पूर्वं या पङ्क्तिः उक्ता वर्तते नाम लोलूयम् इति प्रतीकमुपादाय एकाक्षु धातुषु लित्स्वरस्य च विशेषाभावात् इति या पङ्क्तिः अस्ति एतां पङ्क्तिं वयम् एकवारं पुनः पठिष्यामः। आदौ लोलूयम् इति तत्र उदाहरणं साधयामः। लोलूयं तर्हि तत्र आभीक्षणीयणमुल्च इत्यस्ति किल। तद् व्याख्याता कथयनस्ति किल ञङन्तान्नमुल् ञङन्तात् प्रकृते णमुल् इति प्रत्ययो भवति। कस्मात्
लो लूलु इति यङन्तात् तस्य च लोलूय इति यङन्तत्वं सम्पद्यते एवं खलु ततः णमुल् भवति नित्यवीप्सयोः इति द्वित्वं नाम लोलूय णमुल् लोलूय अम् पूर्वरूपं लोलूयम् इति भवति एवं खलु नित्यवीप्सयोः इति द्वित्वं लोलूयं लोलूयं सम्यक् कथयति अत्र प्रथमलोलूयशब्दः आद्युदात्तः लू इति स्वरितः ततश्चत्वारः प्रचयाः एवं खलु नाम तत्र प्रकृतसूत्रेण अभ्यस्तानाम् आदिः उदात्तः वा णमुलिपरे इति खलु उच्यते अतः पुनः पुनः अतिशयेन वा लूत्वा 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 लूनिच्छेदनि धातोः धातोरेकाचोहलादेः क्रियासमविहारे यङ् इत्यनेन यङ् एवं खलु धातोः द्वित्वम् अभ्यासकार्यम् अभ्यासहरस्वादिकम् अभ्यासस्य गुणः च भवति लोलूय इति भवति तस्य धनाद्यन्ता धातु इत्यनेन धातुसंज्ञा भवति आभीक्षणे णमुल् च इत्यनेन आभीक्षणे अर्थे णमुल् इति प्रत्ययः भवति लोलूय अम् अतो लोपः इत्यनेन अकारलोपः लोलूयम् इति जायते कृन्मयजन्तः इत्यनेन अव्ययत्वं तस्य भवति अव्ययादाप्सुपः इत्यनेन विभक्तिः आयाति तस्याः लुग् भवति लोलूयम् ततः लोलूयं लोलूयम् इति जातं खलु अभ्यस्तस्य आदिः यः वर्तते लो इति तस्य प्रकृतसूत्रेण आदिरणमुलन्यतरस्याम् इत्यनेन विकल्पेन उदात्तविधानं भवति उदात्तत्वे सति तर्हि शेषनिघातः नाम अनुदात्तं पदमेकवर्जम् इति भवति सम्यक् ततः लू इत्यस्य यः ऊकारः वर्तते तस्य उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति तदेव कथयति व्याख्याता लू इति स्वरितः इति ततः परतः विद्यमानानां सर्वेषामपि एकश्रुतिः जायते एवं खलु पक्षे लित्स्वरः एक व्याख्यात्रा उक्तं खलु ततश्चत्वारः प्रचयाः नाम एकश्रुतिः तत्र भवति इति भावः अग्रे किं कथयति पक्षे लित्स्वरः पक्षे तु लित्स्वरः भवति इति भावः एतेन लित्स्वरः च कः उदात्तः स्वरः सः भवति प्रकृते तु अभ्यस्तानाम् आदिः उदात्तः वा णमुलि इति उक्तं खलु लित्स्वरः कः प्रत्ययात् पूर्वम् उदात्तः अतः लित् प्रत्यये परतः यः पूर्वं वर्तते तस्य उदात्तविधानं प्रकृते भवति णमुल् लित् वर्तते खलु ततः पूर्वं विद्यमानः लो लू या तर्हि लूय इत्यत्र यः ऊकारः वर्तते तस्य लित् इत्यनेन उदात्तविधानं पक्षे अवगन्तव्यम् अस्ति उदात्तविधानमेव परन्तु आदिर्मूलन्यतरस्याम् इत्यनेन आदिरुदात्तः विधीयते लिति इत्यनेन तु प्रत्ययात् पूर्वं यः विद्यमानः सः उदात्तः विधीयते इति भावः एवं खलु अधुना व्याख्यात्रा या पङ्क्तिः उक्ता तां पश्यामः आदौ प्रथमां पङ्क्तिं पश्यामः किमुक्तवान् यद्यपि लोलूयमिति प्रतीकम् उपादाय एकाक्षुधातुषु लित्स्वरस्य अस्य च एकाच् ये धातवः वर्तन्ते अस्य च विशेषाभावात् नाम विशेषो न भवति अनेकाजुदाहृतः नाम अतः एव लोलूय इति अनेकाज अत्र उदाह्रियते अथवा उदाहृतः इति हरदत्तग्रन्थात् अभ्यस्तेति निवृत्तं नाम काशिकायामपि एवमेव उदाहरणं स्यात् तत्र हरदत्तः व्याख्याता एवं कथयति अतः अभ्यस्त इति निवृत्तं भवति निवृत्तमिति प्रतीयते तथापि परतया नेयम् आर्थिककथनपरतया अत्र इदं नीयते इति भावः नाम आर्थिकं कथनमेव इदम् इति भावः वस्तुतः नाम आर्थिकं कथनं नाम तत्र अनुवृत्त्यादिलाभकारणात् प्रकृते एवं वक्तव्यम् इति वस्तुतः हरदत्तः तु तत्र युक्त्या वारयति इदं तथापि दीक्षितेन प्रकृते स्वीकृतं वर्तते इति अस्ति विशेषः नागेशः एतां पङ्क्तिम् अथवा एतं विचारम् इतोपि स्पष्टीकरोति वा इति द्रष्टव्यम् अस्ति नागेशेनापि विचारः कृतः वर्तते तत्र कथयति खलु पश्यन्तु
अभ्यस्तानामिति किं कण्डूयं कण्डूयम् एतेन अमैवेति सूत्रे उच्चैःकारमित्युदाहरणे अस्य उपन्यासः हरदत्तकृतश्चिन्त्यः अभ्यस्तानामिति अनुवृत्तिपरवृत्तिविरोधात् अभ्यस्तानामिति अनुवृत्तिपरवृत्तिविरोधः नाम अनुवृत्ति अभ्यस्त इत्यस्य अनुवृत्तिः प्रकृते वृत्तौ अस्ति तत्र विरोधो भवति इति कथयति। यदि तु व्यवस्थितविभाषाश्रयणेन अतिप्रसङ्गनिरासम् अङ्गीकृत्य तदनुवृत्तिः अनावश्यकी इति तदाशयः तदा षष्ठ्योरिति सूत्रस्थेन व्यवस्थितविभाषापरिगणनपरेण भाष्येण विरोधो भवति इति चेत् अत्र प्राचीनानां नाम हरदत्तस्य खण्डनम् अत्रापि दृश्यते। अतः तत् पुरस्कृत्य एव तत्र मूले अभ्यस्तानाम् इति उक्तम्। आर्थिकार्थकथनपरतया नेयम् इति यदुक्तं तत्र तु इतोपि यत्र चिन्तनम् अपेक्षितम् इति मम भाति। अस्तु इति एतत् सूत्रगतः अयं भवति विशेषः। अग्रिमं सूत्रं प्रति तत्र व्याख्याता इङ्गितं करोति अचः इति कथयति। मूले पश्यामश्चेत् तत्र सूत्रं भवति अचः कर्तृयकि इति। प्रकृते अचः इति षष्ठीविभक्तेः एकवचनान्तं भवति। कर्तृयकि इति सप्तमीविभक्तेः एकवचनं भवति। कर्तर्यक् कर्तृयक् कर्तरियक् कर्तृयक् प्रकृते सप्तमी इति योगविभागेन अथवा तत्र केवलसमासः सुप्सुपा सहसुपा इति वा समासः अत्र द्रष्टव्यः कर्तृयकि इत्यत्र। आम् साक्षात् अव्यवहितम् अग्रिमम् इदं सूत्रं भवति। व्याख्याता किं कथयति तदपि द्रष्टव्यम्। इह कीर्यते इत्यादौ इत्वे रपरत्वे च सति अयं स्वरः निर्वाहार्थं तास्यनुदात्ते अस्तु एषः यद्यपि वदिष्यति परन्तु वयं सामान्यतया सूत्रार्थम् आदौ विचारयामः। तदेव आदिर्मूल्यन्यत्र स्याम् इत्यतः आदिः अन्यत्र स्याम् इति अनुवर्तते। कर्षात् ततो घञोन्त उदात्त इत्यतः उदात्त इति च अनुवर्तते। सम्यक् तत्र उपदेशे अजन्तानां सूत्रार्थं पश्यामः। उपदेशे अजन्तानां कर्तृयकि परे कर्तरि यः यक् भवति तस्मिन् यकि परतः आदिः यः भवति सः उदात्तः विकल्पेन भवति इति भावः। सम्यक् इत्यस्ति। तत्र इदानीम् उदाहरणस्य दर्शनात् पूर्वं व्याख्याता किं कथयन्नस्ति इति पश्यामः। इह कीर्यते इत्यादौ इत्वे रपरत्वे च सति अयं स्वरः इष्टः। सम्यक् यक् अस्ति खलु अत्र तन्निर्वाहार्थं तास्यनुदात्तेन गितुपदेशाल्लसार्वधातुकमनुदात्तमन्यमनोः इति सूत्रे समासैकदेशोऽप्युपदेशशब्दः इह अनुवर्तते। सम्यक् क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषा एव अस्ति। सप्तम्या च विपरिणम्यते एवं खलु। सप्तम्या च तस्य विपरिणामो भवति। तदाह उपदेशे जन्तानां किमपि न सूत्रसम्बद्धं सूत्रार्थः कथं लभ्यते इति विवरणं व्याख्यात्रा एतावता कृतम्। अग्रे किं कथयति नन्वेवम् एकं द्वादशधा जज्ञे कश्चन प्रयोगः इत्यादौ इव अन्तर्भूतण्यन्तात् कर्मकर्तृविषयात् जनेर्लटि द्वादश जज्ञे तत्र जनधातुः स्वीकृतः जायते स्वयमेव इत्यत्र एष स्वरः न स्यात्। ये विभाषा इत्यात्वे
सति उत्तरकालम् अजन्तत्वेपि उपदेशे अनजन्तत्वात् चेन्मैवं ये इति विषयसप्तमीम् आश्रित्य प्रत्ययोत्पत्तेः प्रागेवात्वप्रवृत्तेः इत्याहुः कर्तृयकीति। अस्तु, एतत् पुनः द्रष्टव्यम्, एकवारम् उदाहरणं दृष्ट्वा पुनः पठिष्यामि। कर्तृयकीति कर्तृवाचिनि सार्वधातुके विहितः यः यक् तस्मिन् परे इति अस्ति। वस्तुतः पूर्वं यद् विवरणम् उक्तं तद्विवरणं पश्चात् वक्तव्यमेतेन व्याख्यात्रा इति भाति। अस्तु, लूयते इति उदाहरणं पश्यामः। सूत्रार्थः अस्माकं बुद्धौ अस्ति किल, उपदेशे अजन्तानां कर्तृयकि परे आदिः यः सः उदात्तः भवति इति। तत्र लूयते केदारः स्वयमेव, लूयते केदारः स्वयमेव नाम विकल्पेन प्रकृते आद्युदात्तत्वं भवति खलु इत्यस्ति। तद् लूयते इत्यत्र अस्ति विचारः। तत्र प्रकृते सौकर्यातिशयितत्वं यदा विवक्षितं भवति कर्तुः, तदा सः कर्म कर्तृत्वेन प्रयुज्यते, तत् कर्मकर्तृ इत्युच्यते। एवं खलु। अतः लूयते केदारः स्वयमेव कर्मकर्तृप्रयोगः अयम् इति कृत्वा कर्मेव कर्तृत्वेन अत्र भवति। एतत् सर्वम् अस्माभिः पूर्वं पठितं वर्तते। साध्वसिश्छिनत्ति इत्यादिषु पूर्वं पठितमस्ति। अस्तु, तत्र कर्मवत् कर्मणातुल्यक्रियः इत्यनेन कर्मवद्भावः भवति। अतः तद् कर्मवत् एव लकारः यक् यक् चिण्वदिट् भावादयश्च भवन्ति। अतः प्रकृते कर्तृयक् वर्तते। उपदेशावस्थायां च अयं धातुः लु अजन्तः वर्तते। तस्य एव च प्रकृतसूत्रेण अचः कर्तृयकि इत्यनेन विकल्पेन आद्युदात्तत्वं भवति। सम्यक् एवं खलु। ततः नाम लूयते इत्यत्र लू ऊकारः यः सः उदात्तत्वं भजते। ततः अनुदात्तं पदमेकवचनम् इत्यनेन शेषनिघातः भवति, नाम अनुदात्तत्वं भवति। ततः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितत्वं भवति। एकश्रुति इत्यादिकं सर्वं जायते। एवं खलु। अतः लू इत्यत्र यः ऊकारः सः उदात्तः, यकारात् य इत्यत्र यः अकारः सः स्वरितः, ते इत्यत्र यः अस्ति तत्र एकश्रुतिः अवगन्तव्या। आद्युदात्तत्वं यत्र न भवति तत्र पक्षे तास्यनुदात्तेन गितुपदेशाल्लसार्वधातुमनुदात्तमन्योः इत्यनेन यकः यः अकारः वर्तते तस्य उदात्तत्वं भवति। ततः शेषनिघातः, ततः स्वरितः च भवति। समीचीनम्। अतः एव तत्र लूयते केदारः स्वयमेव इति लूयते इत्यत्र विकल्पेन स्वरः ज्ञातव्यः भवति। व्याख्याता कथयति लूयते इति आदिमध्यौ पर्यायेण उदात्तौ तस्यानुदात्तेत् इति ते इत्यस्य अनुदात्तत्वम् इति अस्ति। तस्यानुदात्तेन गितुपदेशाल् ते इत्यस्य अनुदात्तत्वम् इत्युच्यते। अनुदात्तविधानम् इति मया पूर्वम् अन्यथा उक्तं वा इति तत् परिष्करणीयम्। अस्तु, तर्हि इदानीं पुनः व्याख्यात्रा किमुच्यमानम् आसीत् तत् पश्यामः। नन्वेवम् इत्यतः नन्वेवम् एकं द्वादशधा जज्ञे इत्यादौ इव अन्तर्भूतण्यन्तात् नाम जज्ञे इत्यत्र अन्तर्भूतण्यर्थो वर्तते, अन्तर्भूतणिच् वर्तते। ण्यन्तात् कर्मकर्तृविषयात् जनेर्लटि जायते स्वयमेव इत्यत्र एष स्वरः न स्यात्। कर्मकर्तृविषये एकं द्वादशधा जज्ञे इत्यत्र नाम अस्य यदि कर्मकर्तृत्वेन प्रयोगः कर्तव्यः तर्हि जायते स्वयमेव इति जायते इति वक्तव्यं। तदा एष स्वरः न स्यात्। कुतः? ये विभाषा इत्यात्वे सति जायते इत्यत्र ये विभाषा इत्यनेन आत्वं क्रियते खलु। उत्तरकालम् अजन्तत्वे अपि उपदेशे अनजन्तत्वादिति चेन्मैवम्
उपदेशे तत्र जन् जन् इति भवति खलु, तत्र नकारान्तत्वं वर्तते, अजन्तत्वं नास्ति खलु। कथयति ये इति विषयसप्तमीम् आश्रित्य, क्व ये विभाषा इत्यत्र प्रत्ययोत्पत्तेः प्रागेव आत्मप्रवृत्तेः इत्याह। नाम प्रत्ययोत्पत्तेः पूर्वमेव आत्वं भवति, तर्हि तस्य तत्र अजन्तत्वमेव प्रतिपाद्यते। ततः कृत्वा प्रकृते जायते स्वयम् इत्यादिषु अयं स्वरः प्रवर्तते एव इति कश्चन तत्र विचारः अत्र कृतः वर्तते। नागेशे अयं विचारः दृश्यते, नाम शेखरे किं कथयति पश्यन्तु। पक्षे यक्स्वरेण मध्योदात्तम्। अस्तु, उपदेशे किं कीर्यते इत्यादौ इत्वेरपरत्वे च अयं स्वरः यथा स्यादिति। इदञ्च तास्यनुदात्तेदिति सूत्रात् समासैकदेशस्याप्युपदेशपदस्य अनुवृत्त्या सप्तम्याः विपरिणामेन च लब्धम्। न च जनेः अन्तर्भावितण्यर्थात् कर्मकर्तरि जायते स्वयमेव इत्यत्र न स्यात्। उपदेशे अजन्तत्वाभावादिति वाच्यं ये इति विषयसप्तमीम् आश्रित्य प्रत्ययोत्पत्तेः प्रागेव आत्मप्रवृत्तेः। उपदेशे इत्यस्य यगुपदेशे इत्यर्थः इति दिक्। अस्तु, भवतु। तर्हि मूले सूत्रार्थः यः उक्तः तस्य च लक्ष्ये प्रवृत्तिः कथं कर्मकर्तृत्वस्य उदाहरणं प्रकृते स्वीक्रियते, तत्सर्वं मनसि कृत्य आदिर्दात्तविधानं विकल्पेन अत्र अवगन्तव्यं। सम्यक्। अधुना मित्राणि, वयं धातुस्वरप्रकरणस्यास्य अन्तिमं सूत्रं पठामः। सूत्रं भवति, मूले व्याख्यायां च दृश्यते, चङ्न्यतरस्याम् इति। च्यङि इति सप्तमीविभक्तेः एकवचनान्तं पदं भवति। अन्यतरस्याम् इति सप्तमीविभक्तिप्रतिरूपकम् अव्ययं भवति। इदम् अत्र प्रथमे एव पादे तत्र 1800-द्विशततमं सूत्रं भवति। सम्यक्। तत्र चङि इति सप्तमीविभक्तेः एकवचनं भवति। क्षन्तव्यः, एतत् सर्वम् उक्तम्। उपोत्तमं रीति इत्यतः उपोत्तमम् इति लभ्यते। उपोत्तमं किं भवति इति वयं जानीमः। अन्त्यः यः ततः सन्निकटवर्ती यः भवति अच् सः। कर्षात् ततो घञोन्त उदात्तः इत्यतः उदात्तः इत्यनुवर्तते। सम्यक्। सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति उपोत्तमं रीति इत्यतः उपोत्तमम् इति वर्तते, इत्याह उपोत्तमम् इति मूले। चङन्ते धातौ उपोत्तमम् उदात्तं वा, एवं खलु। उपोत्तमम् उदात्तं वा, नाम तस्य विकल्पेन उदात्तविधानं भवति इति भावः। कथयति त्र्यादीनाम् अन्त्यम् उत्तमं। सम्यक्। तस्य समीपम् उपोत्तमं, तत्सर्वमस्माभिः पूर्वं पठितं वर्तते। अणियोरनार्षयोर्गुरुपोत्तमयोः शङ्गोत्रे, एवं खलु। ततः आरभ्य वयम् उपोत्तमं शृण्वन्तः आगताः स्मः, अतः सम्यक्तया अत्र परिचयः अस्ति एव। उदाहरणं वर्तते, मा हि चीकरताम् इत्यस्ति, एवं खलु। कथयति धात्वकारः उदात्तः, पक्षान्तरे चमुदात्तः, मा हि चीकरताम्। अस्तु अस्तु। इति प्रकृते तत्र रूपसिद्धिः कथम् इति चेत् डुक्रियकरणे इति धातुः भवति, ततः णिच् अचोन्यणित्येन धातोः वृद्धिः भवति, रपरत्वादिकं भवति, कारी इति जायते। कारी इत्येतस्य सनाद्यन्ताधातुः इत्यनेन धातुसंज्ञा लुङ्। माङ् योगे नमाङ् योग इत्यनेन अडागमः न भवति। लकारस्य स्थाने तस् इति आदेशः भवति, तस्य तस्थस्थमिपां तान्तन्तामः इत्यनेन तामादेशः। चिलिप्रत्ययः चिलेः स्थाने णिश्रिदुसृभ्यः कर्तृचङ् इत्यनेन चङादेशः भवति, कारी ताम् इति जायते। णेरणिटि इत्यनेन णेर्लोपः भवति, धातोः ह्रस्वः भवति। चङि इत्यनेन कर् इत्येतावतः भागस्य
तत्र द्वित्वं भवति, अभ्यासादिकार्याणि भवन्ति, हलादिशेषः चुत्वादिकं कृत्वा चकर आताम् इति भवति। सन्वद्भावः सन्वल्लघुनिचं परेण ग्लोपे सन्यतः इत्यनेन अभ्यासस्य इत्थं दीर्घो लघुः इत्यनेन तस्य दीर्घः भवति, चीकरताम् इति जायते। अत्र चङन्तः यः भागः वर्तते सः चीकरा इति वर्तते। एवं खलु। तत्र रेफात् परतः विद्यमानः अकारः उत्तमसंज्ञकः भवति। तत्समीपस्थः ककारोत्तरवर्ती यः अकारः वर्तते सः उपोत्तमत्वं भजते। सम्यक्। अतः चङन्ते धातौ उपोत्तमम् उदात्तं वा। सम्यक्। अतः प्रकृते चङ्यन्यद्रस्याम् इत्यनेन ककारोत्तरवर्तीयः अकारः वर्तते तस्य उदात्तत्वं विधीयते। ततः अनुदात्तं पदमेकवर्जं नाम शेषनिघातनियमेन अन्येषाम् अनुदात्तत्वं भवति। ततः ची इत्यस्य यः ईकारः वर्तते सः अनुदात्तः भवति। ततः परतः र इत्येतस्य यः अकारः तस्य अनुदात्तादनुदात्तस्य उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानं भवति। ताम् इत्यत्र यः ता इति वर्तते तस्य एकश्रुतिः जायते, चीकरताम्। पक्षे यदा प्रकृतसूत्रेण उदात्तत्वं न विधीयते तदा तत्र च्यङः सकाशात् लब्धः यः रेफोत्तरवर्ती अकारः तस्य उदात्तत्वं भवति। ततः शेषनिघातादिकं स्वरितादिकं सर्वं पूर्ववदेव भवति इत्यस्ति। तदेव उक्तं पक्षान्तरे चमुदात्तः। व्याख्याता किं कथयति तद् पश्यामः। अदुपदेशात् परत्वेन लसारुधातुक अनुदात्तत्वे कृते चङः एव स्वरे प्राप्ते पक्षे धात्वकारः उदात्तः। पक्षे धातोः अकारः उदात्तः भवति। उपोत्तमग्रहणानुवृत्त्या द्वयोर्न एवं खलु। यतः त्र्यादीनाम् अन्त्यम् उत्तमं तस्य समीपम् उपोत्तमम् इति खलु उक्तं। परन्तु अदुपदेशात् इति लभ्यते, तस्य अनुवृत्तिः भवति। अदुपदेशात् परत्वेन लसारुधातुक अनुदात्तत्वे कृते उपोत्तमग्रहणानुवृत्त्या क्षन्तव्य। उपोत्तमं कुतः? तत्र उपोत्तमं रिति इत्यतः। द्वयोर्न नाम यत्र द्वौ एव भवतः अचौ माहि दधत् कथयति। अत्र विभाषाधेक्ष्योः इति चङ् इति धातुस्वराः नाम त्रयः न लभ्यन्ते खलु। अत्र त्रयादीनाम् अन्त्यम् उत्तमम् इति। तर्हि अत्र उत्तममेव नास्ति तर्हि उपोत्तममपि न लभ्यते। उपोत्तमं यदि न लभ्यते तर्हि चङ्यन्यदर्स्याम् इत्यनेन सूत्रेण उदात्तविधानमपि न कर्तुं शक्यते इति भावः। सम्यक्। इति धातुस्वराः इति कथयति। मूले चापि उक्तम् इति धातुस्वराः। एवञ्च धातुसम्बद्धाः ये केऽपि स्वराः वर्तन्ते ते सर्वेपि स्वराः अस्माभिः अस्मिन् लघुनि प्रकरणे पाठद्वयेन पठिताः। एवं खलु। इदानीं प्रकृतिः द्विधा भवति इत्युक्तं खलु। धातुरूप प्रातिपदिकरूप। धातुसम्बद्धाः स्वराः तु पठिताः। इदानीं प्रातिपदिकरूपाः तत्र प्रातिपदिकरूपिणी या प्रकृतिः तामादाय ये स्वराः सन्ति विहिताः तान् स्वरान् वयम् अग्रिमे प्रकरणे पठिष्यामः। समीचीनम्। अतः प्रकृते तत्र अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयन्नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च धातुस्वरप्रकरणस्य अन्तिमः द्वितीयः च पाठः एषः सम्पन्नः भवति। सम्पन्नं च धातुस्वरप्रकरणम् अत्र भवति। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।